किं ज्योतिस्तव भानुमानहनिमे रात्रौ प्रतीपादिकं स्यादेवं रविदीपदर्शनविधौ किं ज्योतिराख्याहि मे। चक्षुस्तस्य निमीलनादिसमये किन्दिर्धियो दर्शने किं तत्राहं भवान् परमकं ज्योदस्मि प्रभो। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तभक्तानाम् एकदन्तम् उपास्महे एकदन्तमुपास्महे। लौहित्यनिर्जितजपाकुसुमानुरागां पाशाङ्कुशौ धनुरिषूनपि धारयन्तीं ताम्रेक्षणामरुणमान्यविशेषभूषां ताम्बूलपूरितमुखीं त्रिपुरां नमामि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम् उद्धृता वेदसागरात्। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पासुं तव चरणपङ्केरुहभवं विरिञ्चिः सच्चिन्वन् विरचयति लोकानविकलं। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुब्धैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्दश्रुतिझरी। दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणस्त्वमैका नैवासि प्रकटितवराभित्यभिनया। भयत्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्वरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौरी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायोधनरथः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गान्ते लब्ध्वा जगदिदमनङ्गो विजयते। वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना। धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तानः पुरमथितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोप वनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कतिचन चिदानन्दलहरीं।
महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरसि पत्या विहरसे सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानां कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाश्रत्रिवलयत्रिरेकाभिः सातं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरञ्चिः प्रभृतयः यदा लोकोत्सुक्यादमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीं नरौवर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धः कुचकलशविस्रस्तस्तिचयाः हठात्तुट्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ 55 द्विसमधिकपञ्चाशदुदके हुताशे 62 दिवि 230 मनसि च 64 मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरद्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिर्वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिर्दिवं सर्वामुर्वीमरुणिमणिमग्नां स्मरति यः भवन्तस्यत्रस्यद्वनहरिणशालीननयनाः सहोर्वश्या वैश्याः कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्ध्रं ध्यायेद्यो हरमहिषिते मन्मथकलां स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखा तन्विन्
तपन शशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीम् भवानि त्वं दासे मयि वितरदृष्टिं सकरुणामिति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदेयत्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामौ वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्ने त्वमपि वपुरीश स्थिर्यति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भूर्लतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते शश्वन्मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादिक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः करालय्यत्क्षेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटौ वैरिञ्चः परिहरपुरः कैटभविदः कठोरे कोटीरे स्खलिसि जैजम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताद्भृघ्णिभिरणिमाद्याभिरभितो निषेवे नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं त्रणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षतितलमवातीतरदिदम् शिवशक्तिः कामक्षितिरतरविः शीतकिरणः स्मरोऽहंसः शक्रस्तदनु च परामारहरयः अमीरुल्लेखाभिस्त्रिस्रभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोर्निर्दायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः
शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषित्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वौ व्योमत्वं मरुदसि मरुत्सारथिरसि तमापस्त्वं भूमिस्त्वयि परिणतायान्न हि परम् त्वमेव स्वात्मानं परिणमयितो विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन विवृषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिताम् यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसत हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्यः शशिकिरणसारूप्यसरणेर्विधोन्तार्ध्वान्ता विलसति चकोरिव जगति समुन्नीलत्स्मौवितमलमकरन्दैकरसिकं भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिर्यदा दत्ते दोषाद्गुणमखिलमध्यपय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्दाया दृष्टि शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननीं मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटन्ते हेमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धनुष्यौनासीरं किमति न निबध्नाति धिषणाम् धुनोतुन्ध्वान्तं न स्तुलितदलितेन्दिवरवनं घनस्निग्धश्चक्ष्णं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपिनाम् तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बन्धैर्बन्दिकृतमिव नवीनार्ककिरणम् अरालैः स्वाभावादलिकलभः सश्रीभिरलकैः परीतन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्चल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिह ललाटल्लावण्यद्युतिविमलमाभाति तव यद्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासान्यासादुभयमपि सम्भूय च मिथ सुधालेपस्यूति परिणमतिराकाहिमकिरः
भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामा वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुर्जरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमकरन्दैकरसिकं कटाक्षाव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्टा तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्धात् तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि दधति पुराम्भेतुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयतः विभक्तैत्रैवर्णौ व्यतिकरितलीलाञ्जनतया विभातिं त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुविणहरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तूनः पशुपतिपराधीनहृदये दयामित्रै नेत्रैररुणधवलश्यामरुचिभिः नदः शोणो गङ्गा तपनतनयेति ध्रुवमुमुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयै याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषात् जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनेन पैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा शफरिकाः इयञ्च श्रीबद्धच्छदपुटकवाटङ्कुवलयं जहाति प्रत्यूषे निशिच विघटय्य प्रविशति दृशाध्राघीयस्या दरदलितनीलोत्पलरुचा दवीयां सन्दीनं स्नपय कृपया मामपि शिवे अनेनायधन्यो भवति न च ते हानिर्यता वने वा हर्मे वा समकरनिपातो हिमकरः अरालन्ते पाली युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन्नपाङ्गाव्यासङ्गो दिशति शरसन्धानजिषणाम् स्फुरद्गण्डाभोगः प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुहत्यवनिरतमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते
सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्काराश्लाघा चलितशिरसः कुण्डलगणो झणत्कारैस्तारै प्रतिवचनमाचष्ट इव ते असौ नासा वंशस्तुहिनगिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ता शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बः प्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्ञोत्स्नाजालं तव वचनचन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीमाम्लुरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकधिया अविश्रान्तं प्रत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छच्च विमयि सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्तैकवचिभिर्निवृत्तैश्चण्डांशत्रिपुरहरिनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकवलाः विपञ्च्या गायन्ति विविधमपदानं पशुपते स्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैर्पलपिततं त्रिकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतं कराग्रेण स्पृष्टं तुहिनगिरिणा कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मोहरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथङ्कारं भ्रूमस्तव चुबुकमौपम्यरहितम् भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं स्वतः श्वेता काला गरुबहुलजाम्बालमलिना मृणालीलालित्यौ वहति अदधो हारलतिका गले रेखास्तिस्रो गतिगमक गीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरुभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमाना इव ते मृणालीमृद्वीनां तव भुजलतानां चतस्रणां चतुर्भिः सौन्दर्यं सरसिजभवस्तुतिवदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोश्चतुर्णां शीर्षाणां समभयहस्तार्पणधिया नखानामुद्दैर्तर्नवमनिलीनरागं विहसतां कराणान्ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडर्लक्ष्मी चरणतरलाक्षारसचणम् समं देवी स्कन्दद्वीपवदनपीतं स्तनयुगं
तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम् यदा लोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्भः परिमृशति हस्तेन झटिति अमूते वक्षोजामृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसिनः पिबन्तौ तौ यस्माद् विदितवधुसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वहन्त्यम्बस्तम्भेरमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगोबिम्बाधररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रमिडशिशुरास्वाद्य तव यत्कवीनां प्रौढानामजनिकमनीय कवयिता हरक्रोधाज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभिः सरसि कृतसङ्गो वनसिजः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियाम् विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनूभूतौ व्योमः प्रविशदिवनाभिं कुहरिणीम् स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धैर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्तुट्यत इव चिरन्ते मध्यस्य स्त्रुटिततटिनीतीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनयी कुचौ सद्यस्वद्यत्तटघटितकूर्पासभिदुरौ कषन्तौर्दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधा नग्धं देवि त्रिवललिवलीवल्लिभिरिव गुरुत्वौ विस्तारं क्षितिधरपतिः पार्वती निजान्नीतं बादाच्छिद्य त्वयि हरणरूपेण विदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतिं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनकदलिकाण्डपटलिमुभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकटिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भो गिरिसुते निशङ्गौ जङ्घेते विषमविशिखो भाडमकृत यदग्रे दृश्यन्ते दशशरफलापादयुगलीनखाग्रच्छद्मान सुरमकुटशाणैकनिशिताः श्रुतीनामूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीर्ऋणहरिचूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोस्तवास्मै द्वन्द्वाय स्फुटकरुचिरः सालक्तकवते
असूयत्यन्तन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमतवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यन् दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशान रिपुणा हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठि कर्परतुलां कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदा दायान्यस्तं द्रशदि दयामानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिस्तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवककसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसान जहति अतिस्तेषां शिक्षां सुभगमणिमञ्जीर रणितच्छलादाचक्षाणां चरणकमलं चारुचरिते अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशन्तन्वी मध्ये प्रथुरुरसिजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा पुरारातेरन्तः पुरमसि ततस्त्वश्चरणयोः सपर्या मर्यादा तरलकरणा नाम सुलभा तथा हेते नीताः शतमखमुखाः सिन्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमाध्याभिरमराः कथास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतरण्डं निबिडितं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते कलत्रौ वैधात्रं कति कति भजन्तेन कवयः श्रियो देव्या को वा न भवति पथिकैरभिधनैः
महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणग्रहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषि सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यौ शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वत्पदजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरघ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्मै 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 नमो नमः सौन्दर्यलहरी कर्ते सर्वमङ्गलदायिने शङ्कराचार्यवर्याय यतिराजाय ते नमः।